चतुष्षष्ट्यातंत्रै सकलमति संधाय भुवनम् स्थितः तत्तत् सिद्धि प्रसव परतंत्रै पशुपतिः पुनस्त्वं निर्बन्धादखिल पुरुषार्थैक घटना स्वतंत्रं ते तंत्रं क्षितितलमवातीतरदिदम् शिवः शक्तिः कामः क्षितिरथ रविशीतकिरणः स्मरो हंसः शक्रस्तदनुच परामारहरयः अमीर्लेखाभिस्तिसृभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनो निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिसतैः शरीरं त्वं शंभोशशिमिहिर वक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषीत्ययमुभय साधारणतया स्थितः संबंधो वां समरस परानंदपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिस्त्वयि परिणतायां नहि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृषे चक्रस्थं तपनशशिकोटिद्युतिधरं परं शंभुं वंदे परिमिलित पार्श्वं परचिता यमाराध्यन् भक्त्या रविशशि शुचीनाम विषये निरालोके लोके निवसति हि भालोक भुवने विशुद्धौ ते शुद्धस्फटिक विशदं व्योमजनकं शिवं सेवे देवीमपि शिवसमानव्यवसितां ययोः कान्त्या यान्त्याः शशिकिरण सारूप्यसरणेः विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलत् संवित् कमलमकरन्दैकरसिकम् भजे हंसद्वन्द्वं किमपि महतां मानसचरम् यदा लापादष्टादशगुणित विद्या परिणतिः यदा दत्ते दोषाद्गुणमखिलमद्भ्यः
पययिव। तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतम् तमीडे संवर्तम् जननि महतीं तां च समयां। यदा लोके लोकान् दहति महति क्रोधकलिते दयाद्राया दृष्टिशिशिरमुपचारं रचयति। तटित्वन्तं शक्त्या तिमिर परिपन्थि स्फुरणया स्फुरन्नानारत्नाभरण परिणद्धेन्द्रधनुषं। तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षं तं हरमिहिरतप्तं त्रिभुवनम्। तवाधारे मूले सहसमययालास्य परया नवात्मानं मन्ये नवरस महाताण्डवनटम्। उभाभ्यामेताभ्यामुदयविधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननी मज्जगदिदम्।